अदितर्जातमदितर्जानितमं इस समय घर में पूजन चला है। शांतिरंतरिक्षु शांतिः पृथिवी शांतिरापः शांतिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वभू शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु षण्णः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु सर्वारिष्टशान्तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः श्रीपुरन्दराभ्यां नमः माता पितृकमलेभ्यो नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः ग्रामदेवताभ्यो नमः स्थानदेवताभ्यो नमः वास्तुदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमः एतत्कर्मप्रधानदेवताभ्यो नमः सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननः द्वादशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभिप्सितार्थसिद्ध्यर्थं पूजितो यासुरासुरैः सर्वविघ्नहरः तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सर्वदा सर्वकार्येषु नासिते साममङ्गलं येषां हृदयस्थो भगवान् मङ्गलाय तनो हरे तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपदे ते गृह्णन् स्मरामि लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्द्रिवरस्यामोर्धयेष्ठो जनार्दनाय यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानि निधिर्मम अनन्याश्चिन्तयन्तो माम् ये जना पर्युपासते तेषां विद्याभ्युक्तानां योगक्षेमं वहाम्यहं स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं त्वमजं नित्यं व्रजामि शरणं हरिं सर्वेश्वरारम्भकाये सूत्रयस्तु भुवनेश्वरः देवादिशन्तु नः शुद्धिं ब्रह्मेशादिजनार्दना विश्वे सम्माधवं डुण्डिं दण्डपाणिं च भैरवम् वन्दे काशीं गुहां गंगा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानु ब्रह्म विष्णु महेश्वरौ सरस्वती प्रणम्यादौ धर्मकामार्थसिद्धये मङ्गलकामार्थसिद्धये श्रीमन्महागणाधिपतये नमः।